एकविंशं दशकं 21 जम्बूद्वीपादिषु भगवत् उपासनप्रकारवर्णनम्। मध्योद्भवे भुवगिलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वरसंश्रये त्वाम्। ॐ नमो नारायणाय। भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम्। ॐ नमो नारायणाय। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। ॐ नमो नारायणाय। वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम्। ॐ नमो नारायणाय। रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम्। ॐ नमो नारायणाय। वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परचिन्मयात्मन्। ॐ नमो नारायणाय। किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। ॐ नमो नारायणाय। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। ॐ नमो नारायणाय। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन्। ॐ नमो नारायणाय। प्लाक्षेकरूपमयिशाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामणिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयम् च शाके त्वां ब्रह्मरूपमपि पुष्करणाम्नि लोकाः। ॐ नमो नारायणाय। सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन्। ॐ नमो नारायणाय। पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं
नीलाम्बरं धृतकलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ ॐ नमो नारायणाय। सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीगुरुवायूरप्पा शरणं श्रीहरये नमः।